all the devotees for the Bhagavad Gita shloka recitation. All glories to the disciplic succession and Gauranga. Bhagavad Gita Gita Mahatmya by Adi Shankaracharya. Gita Shastram idham punyam yapate prayata puman Vishnu padam avapnoti bhaya shokadi varjita. One who, with a regulated mind, recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain the holy abode such as Vaikunta, the residence of Lord Vishnu, which is always free from mundane qualities based on fear and lamentation. Gitadhyayana shilasya pranayama prayasya cha naiva shantihi papani purva janma kritani cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by grace of the Lord, the reactions of his past misdeeds will not act upon him. Malini mochanam pumsam jalasnanam dine dine sakrit gitamrita samsara malanashinam. One may cleanse himself daily by taking a bath in water, but if one takes the bath even once in a sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavyam Kim Anyai Shastra Vistarai Ya Swayam Padmanabhasya Mukha Padma Vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice. Because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of the Godhead. Bharatamrita sarvasvam Vishnuvakrat vinishritam Gita gandodaka pitva punarjanma navedyate. By drinking the Ganges water of Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of the Lord Vishnu, will never take rebirth in the material world again. One will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopadanishadho khao Dhokta Gopalanandana Partho Vatsa Sudher Bhokta Duktam Ghitamritam Mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. The beautiful nectar of the Gita is the milk, and the fortunate devotees of the fine tasting intellect are the drinkers and enjoyers of that milk. Ekam Shastra Devaki Putra Gitam Eko Devo Devaki Putra Eva Eko Mantrastasya Namnani Yani Karmapi Ekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita sung by Lord Shri Krishna. Only one worshipable Lord, Lord Shri Krishna. Only one mantra is holy names,
and only one duty, devotional service unto the Supreme Worshipable Lord, Shri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. We request all the participants to rename accordingly to the chapter they are reciting. Hare Krishna Mataji. Hare Krishna Mataji. Start with chapter 1. Hare Krishna Sujata Mataji. Hare Krishna Sujata Mataji, please unmute. Hare Krishna. Shall I start, ma'am? Shall I start? I am in a temple, Navanitha Krishna temple, so I can't come in videos. Will it be possible? Okay, ma'am? Please recite Mataji. Please. Okay. Om Shri Krishnaya Parabrahmane Namaha. Srimad Bhagavad Gita Atak Pradhamodhyayah. Arjuna Vishada Yoga. Dhritarashtra Uvacha. Dharmashetre Kurukshetre. Samaveda Yuyutsavah. Mamakaः Pandavaश्चैव किम कुर्वद Sanjaya. Sanjaya Uvacha. Drishtva tu Pandavanikam Vyudam Duryonaस्तदा Acharyamupasangamya Raja Vasanam Apravit Pashyaitam Panduputranam Acharya Mahatim Chamum Yudam Drupada Putrena Tava Sishyena Dhimata Atra Shura Maheshwasa Bhima Arjuna Samayuti Yudhano Viratascha Drupadascha Maharatah Dhristaketuschekitanaha Kashirajascha Viryavan Purujit Kunti Bhojascha Shaibascha Narapungava Yuddhamanyuscha Vikranta Uttamaujascha Viryavan Saubutro Draupadeyascha Sarva eva Maharata Asmakam tu Vishishtaye Tan Niboda Dvijotama Nayaka Mama Sainyasya Samijanyartam Tan Bravimite Bhavan Bhishmascha Karnascha Kripascha Samidinjayah Ashvatthama Vikarnascha Shaumadistadaiva cha Anye cha Bhavavaha Shura Madarte Tyakta Jivitaha Nana Shastro Praharanaha Sarve Yuddha Visharadaha Aparyaptam Tadasmakam Balam Bhishma Bhirakshitam Paryaptam Vidam Etesham Balam Bhima Bhirakshitam Ayaneshu cha sarveshu yada bhagam avastitah bhishmam eva bhirakshantu bhavantah sarva eva hi tasya sanjanayan harsham kuru vriddha pitamaha simhanadam vinadyochaihi sangam tadmau pratabhavan Tada hai Shangascha Biryascha Panavana Kago Mukha hai Sahashaiva Biya Hanyanta sa Saba Shabdastu Mulo Bhavat Tadashve Tataha Shevatair Hair Yukte Mahati Shandena Stitau Madhava Pandava Shaiva Divyo Shango Pradatmatuhu
पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं तद्मौ महाशङ्गं भीमकर्मवृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदा द्रौपदेयाश्च सर्वाशः पृथ्वीपते सौभद्राश्च महाबाहुः शङ्गान् तद्मुः पृथक् पृथक् स घोषो दार्धराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयान् अद व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवर्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदामः महीपते सञ्जय उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावत् एतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्षेऽहं य एतेऽत्र समगातः दार्धराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखताः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्यत् स्थितान् पार्थः पित्रोन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षय स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया पारयाविष्टो विशीर्दर्हितम् अब्रवीत् अर्जुन उवाच दृष्टवेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमा हर्षश्च जायते गाण्डीवं श्रंसदे हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्तुतुं ब्रह्मतीव च मे मनाः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनं महेवे न काङ्गेश विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्गिष्टं नो राज्यं भोगसुखानि च तैमेव वस्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितारः पुत्राः तैव च पितामहा मातुलाः श्वशुराः पौत्राः शैलाः सम्बन्धिनस्तथा एतान् न हन्तुम् इच्छामि ज्ञातोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतोः किं नो महीर्कृते निहत्या दार्धराष्ट्रान्नाह का प्रीतिः शजा जनार्दन पापम् एव श्रेयादस्मान्
हत्वैतान् आताह्यन् इन्ह तस्मान्नारः वयं हन्तुं दार्धराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येते न पश्यन्ति लोपोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथमानेयम् अस्माभिः पापदस्मान् निवृत्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽपि भवत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति श्रियः स्त्रीषु दुष्टासु वार्षणेय जायते वर्णसङ्कराः संकरो नरकैवैव्य कुलज्ञानं कुलश्च वदन्ति पितरो ह्येषां लुप्तपिण्डकक्रियाः दोषैर्येतैः कुलज्ञानं वर्णसङ्करकराकैः उत्साद्यने जातिधर्मः कुलधर्मश्च शाश्वतः उत्सानकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति यनो शुशूरश्रम अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्य सुखलोभेन यत्र अहोपाता महत्पापं कर्तुं व्यवस्थिता वयं यत्र च शुकलोभेन हन्तुं स्वजनम् उद्यातः यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः दार्धराष्ट्रारणे हन्युः तन्मे क्षेमत्रं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः क्रियसङ्के रथोपस्था उपविशत् विसृज्य शस्त्रं चापं शोकसंविघ्न मानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम राम। ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैप्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैत्वद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः
तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममाप्नुयात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वचोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षक्ष्व भारत यं हि न व्यथयन्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनन्योस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता नावभूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमहुदाह्योऽयम् अक्लेदो शोष्य एव च नित्य सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि
अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् तेहि नित्यमवध्योऽयं तेहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मकीर्तिश्च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययां संभवावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणाब्दुपरतं मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हरे कृष्ण। हतो वा प्राप्स्यसि स्वर्गं जित्वा न भोक्ष्यसे महे तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभलाभौ जयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे तिमं शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेह विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकिह कुरु नन्दन बहुशाखाह्यनन्तश्च बुद्धयो व्यवसायिनो यामिमां पुष्पितां वाचं प्रवदन्त्या विपश्चितः वेदवादरतः पार्थ नान्यदासीति वादिनः कामत्मानः स्वर्गपरा जन्म कर्म फलप्रदा क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया परत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्वसत्त्वस्थो निर्युगाक्षेम आत्मवान् यावनर्थ उदापाने सर्वतः संप्लुतोदके तावन् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्यधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते संगोऽस्त्वकर्मणि
योगस्था कुरुनन् कर्मणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समात्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जतातिह उभे सुकृते दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजां बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त्यनामयम् यदते मोहकालीलं बुद्धिर्व्यतितरिष्यति तदगन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदस्थस्यति निश्चला समध्वाचला बुद्धिः तदा योगं यवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभासेत किम् आसित व्रजत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मनि एवात्मनालस्तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेषु अनुद्विग्नं मनः सुखेषु विगतस्पृहः वीतरागो भयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नाभिस्नेहात् तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदस्माहरते चायं कूर्माङ्गानि व सर्वशः इन्द्रियाणीन्द्रियतेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपाश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तास्थित मत्परः वसहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशे विद्यात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भायता शान्तिः असन्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तद्दस्य हरति प्रज्ञां वायुर्नावम् इवम्भसि तस्माद्यस्यो महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी
यस्य जागृति भूतानि सा पश्यतु मुनिः आपूर्यमानम् अचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वा तत्त्वताम्यां प्रविशन्ति सर्वे स शान्तिमप्नोति न कामकामी विहाय कामन्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्रह्मे स्थिते पार्थ नैनं प्राप्य विमुह्यति स्थितवास्यम् अन्तकालेऽपि ब्रह्मा निर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुन संवादे सांख्ययोगो द्वितीयोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसी चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिन्मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भः नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणम् अपि जातु तिष्ठते कर्मकृत् कार्यते ह्यवशा कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्त्वि इन्द्रियाणि मनसः नियम्य रभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विश्यस्यते नियतं कुरु कर्म त्वं कर्म ज्यायो कर्मणः शरीर्यात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसंग समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाचं प्रजापतिः अनेन प्रसविष्यध्वम् एष वोस्त्विष्ट कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयापरम् अवाप्स्यतः इष्टान् भोगान् इवो देवा दास्यन्ते यज्ञभावितः तैर्दत्तान् प्रदायभ्य यो भुङ्क्ते तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुजन्ते ते त्वघं पापः ये पचन्त्यात्म अकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न संभवः यज्ञात् भवति पर्जन्य यज्ञ कर्म समुद्भवः कर्म ब्रह्मोद्भवं विधीय
ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञप्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयतितः तिह यः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्याद् आत्मतृप्तिश्च मानवः आत्मन एव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेन कश्चनः न चास्य सर्वभूतेषु कश्चित् अर्थ व्याप्ष्यः तस्मात् असक्त सततं कार्यकर्म समाचर असक्तो ह्याचरन् कर्म परम् आप्नोति पुरुषः कर्मणेव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुम् अर्हसि यत् यत् आचरति श्रेष्ठः तत्तद्देवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पार्थासति कर्तव्यं त्रिषु लोकेषु किञ्चनः नान् अवाप्तम् अवाप्तव्यं वर्त एवं च कर्मणि यदि ययं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्य पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम् इमा प्रजः सक्ता कर्मण्य विद्वंसः यथा कुर्वन्ति भारत कुर्याद् विद्वनस्तथा सक्तः चिकीर्षु लोकसंग्रहं न बुद्धिभेदं जनायेद अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्वाहम् इति मन्यते तद्वित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मदान् कृत्स्न विनन विचाल्येत् मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्मचेतसः निराशीर्निराममो भूत्वा युध्यस्व विशताज्वरः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मणिभिः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढान् स्थान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्यास्यार्थे रागद्वेषो व्यवस्थितो त्योरना वशमागच्छेत् तो ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मं विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भ्यावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्न अपि वार्ष्णेय बलात् इव नियोजितः श्रीभगवानुवाच काम एषा क्रोध एषा
रजोगुण समुद्भवः महाशनो महापाप्मा विद्येनम् इह वैरिणम् धूमेनावरीयते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानम् उच्यते एतैर्विमोहयत्येषः ज्ञानम् आवृत्य देविहीनम् तस्मात् त्वम् इन्द्रियान् यादो नियम्य भारत ऋषभ पापमानं प्रजहीह्येनं ज्ञान विज्ञान नाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु तस्तु सः एवं बुद्धे परं बुद्ध्वा समस्तभ्या आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे राम हरे कृष्ण ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ चतुर्थोऽध्यायः। श्री भगवान् वाच इमं विवस्यते योगं प्रोक्तवान्यहम् अव्ययम् विश्वामन्मन्वे प्राह मनोरिक्ष्वा कवे ब्रवीत् एवं परंपरा प्राप्तम् इमं राजर्षि योग विदुर सकाले नियमता योगो नष्ट परन्तप सेवायं मया ते दियो योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं होति दुत्तमम्। अर्जुन उवाच अपरं भक्तो पर्यं जन्म विवस्वतः कथमेति द्विजानीयान् त्वमादौ प्रोक्तवान् इति। बहूनि मे व्यतीतानि श्री भगवान् वाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तानि अहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजो न सन्निव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामिधिष्ठाय सम्भाव्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थान धर्मस्य तदान्तमात्मनं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मं नैति मामेति सोऽर्जुन वीतरागभय क्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञान तपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तास्तथैव भजाभयम् मम वर्तमानुर्ब्रवन्ते मनुष्या पार्थ सर्वशः कांक्षन्त कर्माणं सिद्धिं यजन्ति देवताः क्षिप्रमिमांसे लोके सिद्धि भरवती कर्मजा चातुर्वर्ण्यं मया सृष्टं
गुण कर्म विभाग सह तस्य कर्तारमपि मां विद्य कर्तामव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति माम योग विजानाति कर्म कर्मभिन्न से बध्यते एयं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेऽपि तस्मात् त्वं पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो यापि बोध्येयं च विकर्म अकर्मणक्ष बोध्येयं गहना कर्मणो गतिः कर्मण्य कर्म यः पश्येद् अकर्मण च कर्म यः स बुद्धिमानुष्येषु सयुक्तौ प्रतिसन्निम् कर्म कृत यस्य सर्वे समारंभात् काम संकल्प वर्जिता ज्ञानादि कर्माणां तमाहुः पंडितं बुधा त्यक्त्वा कर्म फलां संगं नित्य तृप्तो निराश्रयः कर्मण्येभि प्रवृत्तोऽपि नैव किञ्चित् रोति सः निराशीयत्पचितात्मा त्यक्त सर्व परिग्रह शारीरं केवलं कर्म कुर्वन्ना प्रोति किं विलम् यच्छालाभ संतुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धो च कृत्वापि न विद्यते गत संज्ञस्य मुक्तस्य ज्ञानावस्थित चेतसः यज्ञायाचरत कर्म संग्रमं प्रबलीयते ब्रह्मापर्ण ब्रह्म हवि ब्रह्माणो ब्रह्माणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मानुग्रहं परे यज्ञं यज्ञेनैवोपजुह्यति श्रोतान् दीनातीन्द्रियाणि संयमाग्निषुजुह्यति शब्दादीनि विषयान्ये इन्द्रियाग्निषु जुह्यति सर्वाणि इन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम योगानो जुह्यति ज्ञान दीप्यते द्रव्यज्ञास्तपो यज्ञा योगी यज्ञास्तथा परे स्वाध्याय यज्ञान यज्ञाश्च यतयः ससित व्रताः अपाने जुहित प्राणं प्राणे पानं तथा परे प्राणापान गतिं रुद्ध्वा प्राणायाम परायणः अपरे नियताहारा प्राणान् प्राणेषु जुहति सर्वे पेते यज्ञविदो यज्ञक्षप पितृकल्मषः यज्ञश्चामृत भुजो यान् ब्रह्म सनातनं नायं लोकोऽस्यत्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविद्या यज्ञा विदिता ब्रह्मणो मुखे कर्म जान सिद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्षसे सेयान्ति ज्ञानी यज्ञ परन्तप सर्वं कर्माखिलं पार्थे ज्ञाने परिसमाप्यते तद्वि प्राणिपातेन परिभ्रंशेन सेव्यः उपदेशन्ति ते ज्ञानजे ज्ञानति स्तत्त्वदर्शिनीं यज्ञत्वा एवं शशि पांडव येन भूतानि शेषेण यक्षसा
Hare Krishna, Prabhu. You can drink some water. Hare Krishna. Mataji, shall I continue? Yes, please, Mataji. ज्ञात्वान पुण्योहान् यास्यसि पाण्डव येन भूतानि शेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतम् सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि अथेधांसि समृद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति अज्ञश्वाश्वदधानश्च संशयात्मा विनिश्यति नायं लोकस्ति न परुणः सुखं संशयात्मनः योगसंन्यसत्कर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबन्धन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं यत्स्थं ज्ञानासीनात्मनः चित्तेन संशयं योगमातिष्ठोतिष्ठ भारतः ओम तत्सदित श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योग नाम चतुर्थोऽध्यायः ज्ञान कर्म हरे संन्यास कृष्ण हरे कृष्ण हरे कृष्ण राम हरे राम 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 हरे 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 कृष्ण हरे राम राम हरे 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 राम राम हरे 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 राम कृष्ण हरे राम हरे राम। हरे कृष्ण माताजी। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासा कर्मयोगश्च निश्चेयासकरावुभौ तयोस्तु कर्मसन्न्यास कर्मयोगो विशिष्यते। ज्ञेयः सन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं सबन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालः प्रबद्धन्ति न पण्डितः एकामाप्यास्थितः सम्यक् उभयो विद्यते फलम् यत्संख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च या पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिब्रह्मा नाचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यत तत्त्वेत् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मीषान्मीषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्
ब्राह्मण्यादय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रामिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्मा फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् आयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यास्यस्थे सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् कारयन् न कर्तृत्व न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते न दाते कस्यचितापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः तेषामादित्यवज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठा सत्परायणः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैवाश्वपाके च पंडितः समदर्शिनः इहैव तैर्जिता सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थितः न प्रभुतेति प्रायं प्राप्य नोद्विजेताप्राप्य च प्रियां स्थिरबुद्धिरसम्मूढो ब्रह्माद्वित् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दात्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमाक्षयमश्नुते ये हि संस्पर्शजा भोगः दुःखयोनय एव ते आद्यातन्तवन्त कौन्तेय न ते शूरमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीराविमोक्षणाय कामक्रोधोद्भवं वेगं स युक्ता स सुखी नरः योऽन्तासु सुकोऽन्तरारामः ततार्ता ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभते ब्रह्मनिर्वाणं ऋषया क्षीणकल्मषः छिन्नद्वैधायतात्मानः सर्वभूताहिते रतः कामक्रोधाविमुक्तानं यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनं स्पर्शं कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवुः
प्राणपानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियामनो बुद्धिः मुनिर्मोक्षापरायणः विगतेच्छाभयो क्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकामहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्णा कृष्ण हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे राम हरे राम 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 हरे कृष्णा माताजी. माताजी प्लीज अनम्यूट. गिरिजा माताजी प्लीज अनम्यूट. माताजी. यस माताजी, थैंक यू. हरे कृष्ण. हरे कृष्ण. ओम श्री परमात्मने नमः. अथ षष्ठोऽध्यायः आत्मसंयम योगः. श्री भगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः. यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव. न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन. आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते. योगारूढस्य तस्यैव समः कारणमुच्यते. यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढसदोच्यते. उद्धरेदात्मनात्मानं नात्मानमवसादयेत्. आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः. बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः. अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्. चितात्मानः प्रशान्तस्य परमात्मा समाहितः. शीतोष्णसुखदुःखेषु तथा मानापमानयोः. ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः. युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः. सुहृन्मित्रार्युदासीना मध्यस्थद्वेष्यबन्धुषु. साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते. योगी युञ्जीत सततम् आत्मानं रहसि स्थितः. एकाकीयत चित्तात्मा निराशीरपरिग्रहः. शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः. नात्युच्छ्रितं नातिनीचं चैलाजिनसोत्तरम्. तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः. उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये. समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः. सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्. प्रशान्तात्मा विगतभीः ब्रह्मचारी व्रते स्थितः. मनः संयम्य मच्चित्तो
युक्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमवश्नतः न चाति स्वप्नशीलश्च जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो वेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्ततः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगा वियोगं योगसंज्ञितं सनिश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्री भगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो
दुष्प्रापयति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति हि श्रद्धयोपेतो योगात् चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पदिः एतन्मे संशयं कृष्णा चेतुमर्हस्य शेषतः त्वदन्यः संशयास्य चेता नाह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्रा विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो अभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धिकीभिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे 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 राम राम हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे हरे। अथ सप्तमो अध्याय। श्री भगवानुवाच मया सक्मना पार्थ योगं युञ्जन्मत् आश्रया असंशयं समग्रं मां यथा ज्ञास्यसि तच्च शृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः जज्ञात्वा नेह भूयो अन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिदपि सिद्धये यत्तामपि सिद्धानां कश्चिन्मां वेति तत्त्वता भूमिरापो अन्नो वायु खं मनो बुद्धिरेव च अहंकार इति मे भिन्ना प्रकृतिरष्टधा अप्रियमित्सत्वन्यां प्रकृतिं विद्धि मे परां जीभूता महाबाहो ययेदं धार्यते जगत् एतो दीनीनि भूतानि सर्वाणि इति उपधार्यते अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मते परं तरं न अन्य किंचित् अस्ति धनंजय
मयि सर्वम् इदं प्रोक्तं सूत्रे मणिगणा एव रसो अहम् अप्सु कौन्तेय प्रभा अस्मि शशि सूर्यो प्रणवः सर्वदेषु शब्दखे पौरुषं देषु पुण्यो गन्धा पृथिव्यां च तेजस्मि विभावसो जीवनं सर्वभूतेषु तपसास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमताम् अस्मि तेजस्तेजस्विनामहम् बलं बलवतां च अहं कामरागविवर्जितं धर्म विरुद्धो भूतेषु कामो अस्मि भतश ये च सात्विका भावा राजसा तामसाश्च ये मत्तेवेति तान् विद्धि नात्वाहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मामेभ्य परं द्वयम् देवी ह एषा गुणमयी मया मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया अप्रीहत ज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन आर्तो जिज्ञासुरर्थी ज्ञानी च भर्तर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्ति विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थम् अहं स च मम प्रिय उदारा सर्व एवेति ज्ञानी त्वात्मैव मतम् आस्थितः स हि युक्तात्मा मामेव उत्तमां गतिं बहूनां जनानामन्ते ज्ञानवानां प्रपद्यते वासुदेव सर्वमितिं स महात्मा सुदुर्लभः कामै सतस्तै अर्थ प्रपद्यन्ते अन्य देवताः तं तं नियम आस्थाय प्रकीर्तया नियता स्वया यो यो यां तनुभक्त्या श्रद्धयार्चितुम् इच्छति तस्य तस्याचलां श्रद्धां तामेव विधाम्यहम् स तया श्रद्धया युक्तः तस्याराधनामीहते लभते च ततः कामान् मया विविहितान् तान् अन्त्वतु फलं तेषां तद्भवते अल्पमेधसां देवान् देवजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमपन्नं मन्यते मां बुद्धया परं भावं जानतो मम व्ययम् अनुत्तमम् न अहं प्रकाश सर्वस्य योगमाया समावृता मूढो अयं नाभिजानाति लोको मां जम् अवयम् वेदाहं समितानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तमन्गतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोह निर्मुक्ताः भजन्ते मां दृढव्रतः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुःखिसन् मध्यात्मं करं चाखिलम् साधिभूतादिदेवं मां साधियज्ञ च ये विदु प्रायेण काले अपि च मां ते विदुर्युक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्याय हरि ओम तत्सत्।
हरे कृष्ण हरे कृष्ण हरे राम कृष्ण हरे राम कृष्ण राम राम कृष्ण हरे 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 राम हरे राम राम हरे राम हरे हरे राम हरे कृष्ण हरे कृष्ण राम हरे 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 राम राम राम। हरे कृष्ण शिशिर प्रभु जी। हरे कृष्णा शिशिर प्रभु जी, प्लीज अनम्यूट। हरे कृष्ण शिशिर प्रभु जी। ओम श्री परमात्मने नमः। अथ षष्ठमोऽध्यायः अक्षर ब्रह्मयोग। अर्जुन उवाच किं तद्ब्रह्मजिमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं सूत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावो ध्रुवकरो विसर्गः कर्मसङ्गितः अधिभूतं क्षरोभावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहभूताम्बर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रयाति समदभावं याति नास्त्यत्र संशयः यं यं भाति स्मरन् भावं त्यजन्त्यर्थे कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्यत मयर्पितमनो बुद्धिर्मामिवैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा परमं पुरुषं दिव्यं याति नात्पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनुरणीयं समनुस्मरेत्य सर्वस्य चाहं सर्वस्य दातारमतिरूपम् आदित्यवर्णं तमसा परस्तात् प्रयाणकाले मनसा क्रमेण भक्त्या युक्तो वाण सैव ध्रुवोर्मध्ये प्राणमवेश्य सम्यक् सकं परं पुरुषमुपैति नित्यम् यदाक्षरं वेदविदो वदन्ति विशन्ति यत्यतयो वीतरागाः यदेशन्तो ब्रह्मचर्यं चरन्ति तते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोबुद्धि निरुध्यत मूर्ध्याध्यात्मनः प्राणम् आस्तिको यगधारणम् ओमेत्येकाक्षरं ब्रह्म बाह्यरन्मनुस्मरन् यः प्रयाति तदं देहं स याति परमं गतिम् अनन्यते। हरे कृष्णा प्रभु जी, प्लीज अनम्यूट योरसेल्फ। हरे कृष्णा जी प्रभु जी। अनन्यततः सततं यो मां स्मरति तन्नित्यसः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनालोकः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यब्रह्मणो विदुः रात्रिं युगसहस्रान्तं तेहोरात्रविदो जनाः अव्यक्ताव्यक्तयः सर्वः
प्रभवन्त्यहरागमे रात्र्यागमे प्रणीयन्ते तत्रैवाव्यक्तसंगते भूतग्रामरसैवायम् उद्भूत्वा प्रलीयते रात्र्यागमेव सह पार्थ प्रभवत्यहरागमे परस्तस्मात् भावन्यो व्यक्तव्यक्तात् सनातनः यस सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षरैत्युक्तः समाहुः परमां गताः प्रियं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्तुनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले तनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातायन्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चन्द्रमसं ज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया याचनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थसानं योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम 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 हरे कृष्ण राम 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 हरे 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 राम राम हरे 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 राम हरे राम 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 हरे हरे कृष्णा राम माता राम हरे हरे कृष्णा। जी। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते प्रियतमं प्रवक्ष्याम्यन्ये सूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षागमं धर्म्यं तु सुखं कर्तुमव्ययम् अश्वदधाना पुरुषा धर्मस्य यत्परन्तप आप्राप्य मां निर्वर्तन्ते मृत्यु संसारे वर्तमनि मया ततम् इदं सर्वं जगत् अव्यक्तमूर्तिना मतिस्थानि सर्वभूतानि न चाहं त्वेष्वस्थितम् न चामतिस्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्यजा भूतस्थो ममात्मा भूतभावना तथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मध्यस्थानीत्युपधारया सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामि कल्पक्षे पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वां दृष्टभ्य सृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसं प्रकृतिर्वशात् न चामां तानि कर्माणि वर्तन्ते धनञ्जय उदासीना असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः स्तूयते सा चराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मूढा मानुष्यं तनुमाश्रितम् परं भावमाजानन्तो मम भूतमहेश्वरम् मोघाशामोघकर्माणो मोघज्ञानाभिचेतसा
राक्षसी मासुरीं चैव प्रकृतिं मोहिनी श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्त्रश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ते यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तु अहं यज्ञा वदाहमहमौषधम् मन्त्रोऽहमहं वाच्यम् अहम् अग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओंकारं ऋक्सामयजुर्वेद च गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभव प्रलयास्थानं निधानं बीजमव्ययम् तपाम्यहं वर्षं विमोहां सृजामि च अमृतं चैव मृत्युं च तदा असच्चाहम् अर्जुन त्रैविध्यमां सोम पापूत पापा यज्ञैर्त्वा स्वर्गतिं प्राप्नुयन्ते ते पुण्यमोक्षां सुरेन्द्रलोकम् अश्नान्ति दिव्यान् एतं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मृत्युलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यात् चिन्तयन्तो मां ये जनाः पर्युपासते तेषां विद्यायुक्तानां योगक्षेमं वहाम्यहम् ये पेयन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्तवेन तज्जयन्ति ते यान्ति देवव्रताया देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूते च यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या उपहर्तम् अस्नामि प्रेतात्मनाः यत् करोसि यद् अध्नासि यत् जुहोसि ददासि यत् तपस्यसि कौन्तेय तत् कुरुस्म दर्पणम् शुभाशुभफलैरेवं पोषते कर्म बन्धने संन्यासयोगयुक्त आत्मा विमुक्तो मामुपैष्यति समोऽहं सर्वे भूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्य सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्ते प्रतिजानीहि मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युपापयोनः स्त्रियो वैश्या तथा शूद्रा तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यं लोकं मिमं प्राप्य भजस्य मां मन्मना भव मद्भक्तो मध्यजि मां नमस्कुरु मामे वैश्यति युक्ते वैवम् आत्मनं मत्परायणः।
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजयोगो नाम नवमोऽध्यायः। हरे हरे कृष्ण कृष्ण हरे हरे राम राम हरे कृष्ण कृष्ण हरे हरे राम कृष्ण कृष्ण हरे हरे कृष्ण राम हरे राम कृष्ण राम कृष्ण राम हरे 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 कृष्ण हरे राम कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी, प्लीज स्टार्ट। हरे कृष्ण Yes. ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणा प्रभवन्न महर्षयः अहमादिर्देवानां महर्षीणां च सर्वशः यो माम यमनादीञ्च वेति लोकमहेश्वरम् असम्मूढस्य समर्थेषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं तमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तता मद्भावा मानसा जाता येषां लोक इमां प्रजाः एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां मुदा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मापुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मनो भावस्तु ज्ञानदीपेन भास्वत अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् अहुस्तामृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्धृतं मन्ये यन्मान् वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याविर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठति कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् विस्तरणेनात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मगुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यनामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मुतामस्मि
नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोधसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वतः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धिं माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणां मर्यया चास्मि यमः संयममतामहम् प्रह्लादश्चास्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहम् यशाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गणामादिरन्तश्च मध्यं चैव हमार्जुन अध्यात्मविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीवाक्च नारीणां स्मृतिर्मेधा धृतिक्षमा बृहस्साम तथा साम्नं गायत्री छन्दसामहम् मासानां मार्गशीतोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुनुषा कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीतताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यान् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तद्दोषतः प्रोक्तो विभूतेर्विस्तरो मया यद्विद्विभूतिमत्सत्त्वं श्रीमदूर्चितमेव वा तत्तदेवागच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन इष्टव्याख्यमिदं कृष्णम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम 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 हरे कृष्ण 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 हरे राम हरे राम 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 हरे कृष्ण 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 हरे
Hare Krishna Chandrasekhar Prabhuji, please unmute yourself. Yeah, unmute. Yeah, done. Hare Krishna. Thank you. Arjuna uvacha madanagrahaya paramam guhyamadhyatmasangnitam matvayoktam vachestena mohoyam vigato mama bhavapyayo hi bhutanam srutau vistarasho maya tvattak kamalapatraksha mahatmyamapi chamyayam evametadhyatata tvam atmanam parameshvara drashtumiच्छामि te रूपम् ऐश्वरं पुरुषोत्तमा मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याचर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्या सचराचरं मम देहे गुडाकेश इच्छान्या द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरं सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाचर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथां भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषिं च सर्वानुरगान् च दिव्यान् अनेकबहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिनं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तनलार्क द्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मान् अमीहि त्वां सुरसङ्गा विशान्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतच्छोष्मपाच्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिता चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहूदंष्ट्रकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभःस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालनलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वैः सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशना
वनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लीलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्राः प्रतपन्ति विष्णो अख्याहिमेको भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समहर्तुमिह प्रवृत्तः ऋते पित्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व चित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युद्धस्व जेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहुष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमेरन्महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुण शशाङ्कः प्रजापतिस्त्वं प्रतितामहच्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताददा पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि इच्छापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोतमाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्य च गुरुर्गरीयान् न त्वत्समोऽस्य अस्त्यभिद्यिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपक्षक्य अहं नृलोके द्रष्टुं त्यदन्येन कुरु प्रवीरा माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृग्ममेदं पिपेतभिः प्रीतमानाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा
अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे हरे राम हरे राम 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 हरे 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 राम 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 हरे हरे। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ भक्ति योगो नाम द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गति दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अदैतदप्यशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः।
यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यश्च च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यधः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न चोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समश्चत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम 12-ओऽध्यायः। हरे कृष्ण हरे राम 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 हरे हरे राम हरे राम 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 हरे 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 राम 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 कृष्ण कृष्ण हरे हरे। हरे कृष्ण। अथ त्रयोदशोऽध्यायः। श्री भगवानुवाच अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञानमेव च एतद्वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्याभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञान इति तद्विदः। क्षेत्रज्ञान चापि मां वेत्ति सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यत्तज् ज्ञानमतं मम तत्क्षेत्रं यच्च यद्रक् यद्विकार्यतश्च यत् स च यत्प्रभावश्च तत्समसेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमग्धिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैक्यं च पञ्चचेन्द्रियगोचरः। इच्छद्वेषसुखं दुःखं सङ्गताश्चेतनधृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषणदर्शनम्। असक्तिरनाभिष्वङ्गाः पुत्रधार्यहदिषु नित्यं च समाचित्वम् इष्टानोष्टोपपातेषु। मयि चान्येन योगेन भक्तिरव्यभिचारिणी विविक्तदेशस्थितं हरति जनसमाधि। अध्यात्मज्ञानतत्त्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानम् तथा प्रवक्ष्यामि यज्ञात्मात्रमस्मते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते। सर्वतः पाणिपादं तत्
सर्वतो शिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् अवरात् तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभरे चैव निर्गुणं गुणभोक्तः च। बहिरन्तश्च भूतानाम् आचारं चरमेव च स्थितमस्तद्भौम्नां दुरास्तां चान्तिके च अविक्तानां च भूतेषु विभक्ताम् इव च स्थितं भूता भर्ता च तज्ज्ञानज्ञेयं ग्रहस्मि प्रभविष्णु च। ज्योतिषाम् अपि तज्ज्योतिष तमस परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठिताम् इति क्षेत्रं तथा ज्ञेयं चोक्तं समासता मदभक्ता एतद् विज्ञाय मदभव्यपपादेते। प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश्च गुणांश्चैव विधि प्रकृति संभवीन् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदा सद्यो न जन्मसु उपद्रष्टा अनुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तोः देहेऽस्मिन् पुरुषो परः। या एवं वेत्ति पुरुषं प्रकृतिं च गुणे सः सर्वथा वर्तमानोऽपि न स भूयो विजयते। ध्यानेतात्मानि पश्यन्ति केचित् आत्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवम् अजानता श्रुत्यान्येभ्यः उपासते तेऽपि च तिरान्त्येत्यैव मृत्युं श्रुतिपरायणा। यावत् सञ्जायते किञ्चिता सत्त्वं स्तवर्जङ्गमां क्षेत्रक्षेत्रजं संयोगात् तद्विधि भरतर्षभा। समः सर्वेषु भूतेषु तिष्ठन्तः परमेश्वरं विनयत् स विनश्यन्तं यः पश्यति स पश्यति। समां पश्यन् हि सर्वथा समवस्थितम् ईश्वरं न हि नस्त्यात्मानात्मानं ततो याति परं परां गतिम्। प्रकृतिरेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकार्तरं स पश्यति। यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पादयेत् तदा। अनादित्वं निर्गुणत्वात् परमात्म्यम् अव्यय शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं संस्यात् आकाशं नोपलिप्यते सर्वत्र वशिष्ठो देहे तथात्मानोऽपि लिप्यते। यथा प्रकाशयत्येक कृत्स्नं लोकमिमं रवि क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयाति भारत। क्षेत्र ज्ञानोरेवम् अंतरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च यविदुर्यान्ति मे ते परम्। ओम तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्र क्षेत्रज्ञयोः विभागयोगो नाम त्रयोदशोऽध्यायः। श्री
हरे कृष्ण हरे कृष्ण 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 राम हरे राम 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 हरे राम हरे हरे राम हरे राम हरे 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 कृष्ण राम हरे कृष्ण राम राम हरे राम हरे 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 कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः गुणत्रय विभागः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानैज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदै ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च। मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिरहं बीजप्रदः पिता। सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा। सर्वद्वारेषु देहिस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वत्वमित्युत। लोभप्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस् एतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस् एतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं यान्ति देहभृत् तदोत्तमविधान् लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। ज्ञानं गुणेभ्यः कर्तारं यथा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानीतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच
कैर्लिङ्गे स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथञ्चैतांस् स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशिञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण हरे राम राम हरे हरे कृष्ण हरे राम हरे हरे कृष्ण। Hare Krishna Prabha Mataji, please unmute yourself. అన్మ్యూట్ అయ్యిందండి. Okay Mataji, Ji Mataji, Hare Krishna. హరే ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ పంచదశోऽధ్యాయः. పురుషోత్తమయోగో నామ పంచదశోऽధ్యాయः. శ్రీభగవానువాచ ఊర్ధ్వమూలమధః శాఖम् అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్ అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాలాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తథా పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యథా ప్రవృత్తి ప్రసృతా పురాణే నిర్మాణమోహాజితసంగదోషాధ్యాత్మనిత్యా వినివృత్తకామాః ద్వంద్వైర్విముక్తాः సుఖదుఃఖసంజ్ఞైర్గచ్చन्त्यమూఢాः పదమవ్యయం తత్ న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ మమైవాంశో జీవలోకే జీవభూతः సనాతనః మనఃషష్ఠానీంద్రియాణి ప్రకృతిస్థాని కర్షతి శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్ శ్రోత్రైం చక్షుస్పర్శనైం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः
यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नै चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनैश्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। कृष्णार्पणमस्तु। हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण राम राम हरे राम राम हरे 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 राम हरे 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 कृष्ण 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 हरे राम हरे हरे राम हरे हरे राम हरे राम राम हरे कृष्ण माता जी। ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ षोडशो अध्याय देवी तथा आसुरी स्वभाव। श्री भगवान उवाच अभयं सत्व संशुद्धि ज्ञानयोगा व्यवस्थिते दानं दमश्च यज्ञश्च स्वाध्यायस्तपः आर्जवम् अहिंसा सत्यं क्रोधश्च त्यागः शान्तिपैष्णुमा दया भूतेषु लौलुप्तं मार्दवं हीरचापलं तेजश्चमादृतिः शौचं द्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदम् आसुरीम् देवी सम्पदि मोक्षाय निबन्धाय आसुरीमता मा सृचा सम्पदं देवी अभिजातो असि पाण्डवा द्वौ भूतसर्गो लोके अस्मिन् देव आसुर एव च देवो विस्तरश्च प्रोक्तम् आसुरं पार्थ मे शृणु प्रवृत्तिं चानुवृत्तिं च जना विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परं सम्भूतं किमन्यं यत् कामहेतुकम् एतामदृष्टिवस्तभ्य नष्टात्मानो अलप्तबुद्धया प्रवर्तितग्र कर्माणः क्षयाय जगतो हिताः कामामाश्रितं दुष्पूरं दम्भमानदान्वितः मोहाद्
एत्वाद सद्ग्राहन् प्रवर्तन्ते अशुचिव्रताः चिन्तां परिमेयां चाप्रलान्त उपाश्रिता कामपभोग परमाम् एतावदिति निश्चिता आशापाशशतैर्बुद्धा कामा क्रोधपरायणा इर्हन्ते कामभोगार्थ मन्यायेन सज्जयान् इदम् अद्य मया लब्धमिमं प्रास्ये मनोरथम् इदम् अस्तिदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुन् निश्चेचापरा नपि ईश्वरो अहम् भोगी सिद्धो अहम् बलवान् सुखी आढयो अभिजनवानस्मि को अन्यो अस्ति सो सदृशो मया यक्षे दश्यामि मोदिष्य इत्यज्ञान विमोहिता अनेक चित्त विभ्रांता मोहजाल समावृता प्रशक्त काम भोगेषु पतन्ति नरके अशुचो आत्मसंभाविता स्तब्ध धनमान मदान्विता यजन्ते नाम यज्ञस्ते दम्भेना विधिपूर्वकम् अहंकार बलं दर्पं कामा क्रोध च संश्रिता मामात्मपरदेहेषु प्रद्विषन्तो अभ्यसूयकाः आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्येव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरके नरकस्येदं द्वारं नाशना आत्मनः काम क्रोध तथा लोभ तस्मात् एतत्त्रयं त्यजेत् एते विमुक्त कौन्तेय तं द्वारे त्रिभिः नरः आचरति आत्मश्रेयः तथा याति परां गतिम् या शास्त्रविधिमृत्सर्ज्य उत्सर्ज वर्तते कामकारतः न सा सिद्धिम् अवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्य अकार्य व्यवस्थितो ज्ञात्वा शास्त्रविधान उक्तं कर्म कर्तुम् इह अर्हसि इति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दैव असुर संपदि विभाग योगो नाम षोडशोऽध्याय हरे कृष्ण हरे कृष्ण हरे राम राम हरे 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 कृष्ण माता जी। हरे कृष्ण माता जी। Unmute yourself. हरे कृष्ण। हाँ, हरे कृष्ण माता जी, प्लीज स्टार्ट। हरे कृष्ण। हरे कृष्ण। ओम नमः श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच यो शस्त्रविधिमुत्सृज्य जयन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्तमाहो रजस्तमः। श्रीभगवानुवाच श्रीविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्तानुरूपा सर्वस्य सर्वो श्रद्धा भवति भारत। श्रद्धामयोऽहं पुरुष जो यच्छुद्ध स एव स।
जजन्ते सात्विको देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणांश्चन्ये यजन्ते तामसः जनाः अशस्त्रविहितं घोरं तप्पन्ते ये तपोजनः दम्भाहंकार संयुक्ता कामरागो बलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मञ्चैवन्तः शरीरस्थं तान् विद्धासुरनिश्चयान् आहारस्तपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपोस्तथा दानं तेषां भेदो मिमं शृणु आयुः सत्तबलारोग्य सुख प्रीतिविवर्धनः रसः स्निग्धः स्थिरः हृदा आहारः सात्विकप्रियः कटम्ला लवणातुष्ण तीक्ष्ण रुक्ण विदाहिनः आहारः रजोशिष्टः दुःखशोकमयोप्रदः यातयामङ्गतो रसं पूर्तिपर्शोऽसि संजयत् उच्छिष्टमपि चामेद्धं भोजनं तामसो प्रियम् अफलाकाङ्क्षिभिः योग्यविधिष्टयुज्यते द्रष्टव्यो मे वेति मानः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमशिष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवदीज गुरु प्राज्ञ पूजनं स च मार्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तपयुच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् श्रद्धायाभ्यसनं चैव भङ्गयं तपयुच्यते मनो प्रसाद सम्मत्तं मौनमात्मविनिग्रह भाव संशुद्ध सुसंशुद्धिरित्येतत् तपोमान समुच्यते श्रद्धया परयो तप्तं तपस्तं त्रिविधं नरै अफलाकाङ्क्षिभिः युक्तै सात्विकं परिचक्षते सत्कारो मनपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रक्तं राजसं चलमध्रुवं मुरोग्राहेणात्मनो यत्पीडया क्रियते तपः परस्येत् साधनार्थं वा तत्तामसमुदारितं दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पत्ते च तद्दानं सात्विकं स्मितं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मितम् आदेशकाले यद्दानं पत्रे अभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदारितम् ओम तत्सदिति निर्देशो ब्रह्मणो त्रिविधो स्मितः ब्रह्मणास्तेन वेदाश्च यज्ञश्च विहिताः पुरा तस्मादोमितुद्दारित यज्ञदान तपः क्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्तानभिसन्धाय फलं यज्ञ तपः क्रिया दान क्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे सद्भावे च सदित्ते तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चच्यते कर्म चैव तदर्थीयं सदित्ते अभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् आशदित्युच्यते पार्थ न च तत्प्रेत्य नह्य ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे राम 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 हरे हरे कृष्ण हरे हरे राम हरे राम राम हरे राम हरे राम हरे राम हरे हरे कृष्ण। ओम श्री भगवते वासुदेवाय नमः। ओम श्री भगवते वासुदेवाय नमः। ओम श्री भगवते वासुदेवाय नमः। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षयोगायः। अर्जुनोवाच संन्यासस्य महाबाह तत्त्वमिच्छामि वेदितुं त्याग्यस्य च ऋषिकेश पृथक् केशिनिसूदन। श्री भगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कामया विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषवदित्यागे कर्म प्राहुर्मनीषिणः
यज्ञदान तपः कर्म न त्यज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भारत सत्तमा त्याग हि पुरुष व्यग्र त्रिविधः संप्रकीर्तितः यज्ञदान तपः कर्म न त्यज्यं कार्यमेव तत् यज्ञदान तपश्चैव पावनानि मनीषिणाम् एतन्यापि तु कर्माणि सङ्गं त्यक्ता फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणोपपद्यते मोहतस्य परित्यागस्तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विकमतः न द्वेष्टा कुशलं कर्म कुशलिनानुसज्जते त्यागी सत्तः समाविष्ट मेधावी छिन्न संशयः न हि देहाप्रीतसख्यं त्यक्तुं कर्मान् शेषतः यस्तु कर्म फलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यात्यागिनं कृत्या न तु सन्न्यासिनं त्यजेत् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्यीकृत्यान्ते प्रोक्तानि सिद्धाय सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधम् विविधश्च पृथक् चेष्टा दैवं चैवत्र पञ्चमम् शरीराबन्धवीर्यात् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं साधि कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वं न स पश्यति दुर्मतिः यस्य नाहङ्कृता भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् अन्नहन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविध कर्म चोदना कराणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रच्यते गुणसंख्याने यथा वज्रेणुतान्यपि सर्वभूतेषु येनैकं भावम् आप्यायमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधि शक्तिकम् पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधम् विद्धि सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नव्यकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्त्वर्थबदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितं रागद्वेषतः प्रीतम् अफलप्रिप्सु न कर्म यत्तत् शक्तिकमुच्यते यत्तु कामेप्सु न कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद् राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गः अनहंवादी धृत्युत्साहः समन्वितः सिद्ध्या निर्विकारः कर्तृ उच्यते रागी कर्म फलप्रिप्सुर्लुब्ध हिंसात्मको शुचिः हर्षशोकनितः कर्ता राजसः परिकीर्तितः अयुक्तः प्रवृत्तः स्तब्धः षड्नैष्ठिककलशः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं हितश्चैव गुणतस्त्रिविधं सिनो प्रच्यमानमशेषेण पृथक्त्वेन धनञ्जयः प्रवृत्तिं च निवृत्तिं च कार्यकारी भयाभये बन्धन मोक्षं च या वेत्ति बुद्धिः सपर्थ सात्विकी यया धर्मम् अधर्मं च कार्यमेव च
अयथावत् प्रजानाति बुद्धिः स पार्थ राजसी अधर्मं धर्ममिति या मन्यते तामसावृता सर्वार्थान् विपरीतांश्च बुद्धिः स पार्थ तामसी धृत्या यया धारयति मनः प्राणेन्द्रिय प्रियः योगेन व्याभिचारिण्या धृतिः स पार्थ सात्विकी या तु धर्मकामर्थं धृत्या धारयत्यर्जुन प्रसंगेन फलाकाङ्क्षी धृतिः स पार्थ राजसी या सप्तं भयं शोकं विषादं मदमेव च न विमुञ्चन्ति दुर्मेधा धृतिः स पार्थ तामसी सुखं पिदानीं त्रिविधं शृणु मे भारतर्षभ अभ्यासात् रमते यत्र दुःखं तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषेन्द्रिय संयोगात् यत्तदग्रे अमृतपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहान आत्मनः निद्रालस्य प्रमादोत्थं तत्तमसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण क्षत्रिय विशं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावं प्रभवैर्गुणैः शमदमस्तपः शौचं शान्तिरर्जवमेव च ज्ञानं विज्ञानमस्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजः धृतिर्दाक्ष्यं युद्धे च व्यपलायनं दानमीश्वरभावश्च क्षत्रं कर्म स्वभावजम् कृषि वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्मं शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण् विरतः संसिद्धिं लभते नरः स कर्माणि रतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रकृतिभूतानां येन सर्वमिदं ततं स कर्माणां समभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मविदो नः परधर्मं सनुष्ठितः स्वभावनीयतं कर्म कुर्वान्नप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वाणां हि दोषेण धूमेग्नगेरिववृतः असक्ता बुद्धिः सर्वत्र जितत्वं गतस्पृहः निष्कर्म सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्त यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्त धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषभूतस्य च विविक्तसेवी लघ्वासी यत वक्काय मानसः ध्यानयोगोपरि नित्यं वैराग्यं समुपसृतः अहङ्कारं फलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न सचति न कंसति समः सर्वेषु भूतेषु मद्भक्तिं लभते परम् भक्त्या मामभिजानाति यावन्यस्तस्मि तत्त्वतः ततः तत्त्वतः ज्ञात्वा विशति तदनन्तरम् सर्वकर्माण्यपि यः सदा कुर्वाण मद्व्यपश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् करिष्यसि अथ चित्तम् अहङ्कारं न श्रोष्यसि विनक्ष्यसि
यदहङ्कारमश्रित्य न युत्स इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वन्नियक्षति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् इच्छसि यन्मोहात् करिष्व सर्व अशोभितात् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं गच्छसि शाश्वतम् इति ते ज्ञानम् अख्यातं गुह्यतरं मया बिम्बिषैतदशेषेण यथिच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टसि मे दृढोमेति तत वक्ष्यामि ते हितम् मन्मना भवमद्भक्तः मद्जाजी नमस्कुरु मामे वैश्यासि सत्यं ते प्रतिजाने प्रियसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यां न च पञ्च अभ्यसयति य इदं परमं गुह्यं मद्भक्तिश विधास्यति भक्तिं मयि परं कृत्वा मामे वैश्यस्य संशयः न च तस्मान्मनुष्येषु कश्चिन् विप्रियकृत्तमः भविता न च मे तस्माद्यन्यः प्रियतरः भुवि अध्यसेते च ज इमं धर्म्यं संवादमावयः ज्ञानयज्ञेन तेनाहम् अमिष्टः स्यामीति मे मतिः श्रद्धावान् श्रूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभं लोकान् प्राप्नुयात् पुण्यकर्मणः कच्चिदेतत् श्रुतं पार्थ तैकग्रेण चेतसा कच्चिज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टमोहसिद्धिर्लब्धा तत्प्रसादं मयाच्युत स्थितस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्याह वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं मश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादच्छ्रुतवनेतत् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादमिम् अद्भुतं केशवार्जुनयोः पुण्यां हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरे विस्मयामि महन् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयभूतिर्ध्रुवनीतिर्मतिर्मम ॐ श्रीमद्भगवद्गीता यथा की जय इति श्रीमहाभारते संहितं वैहासिकं विश्वप्रमाणे श्रीमद्भगवद्गीता श्री कृष्ण अर्जुन संवादे मोक्षयोगाय अष्टादशाध्याय हरे कृष्ण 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 हरे राम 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 हरे कृष्ण हरे राम हरे राम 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 हरे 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 राम हरे राम राम हरे राम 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 हरे राम हरे राम राम हरे राम हरे हरे कृष्णा हरे कृष्णा
हरे कृष्णा माता जी। सभी को हरे कृष्णा, सभी को हरे कृष्णा। हरे कृष्णा माता जी। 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 हरे कृष्णा। Hare Krishna, सभी को Hare Krishna. Thanks to all dear devotees to joining, chanting and listening Bhagavad Gita on auspicious day. Thanks to Guneshri Mataji and Nedravati Mataji for co-hosting, and thanks to Nama Nisradas Prabhuji for giving us this platform for chanting, listening Bhagavad Gita shloka as auspicious day. Hare Krishna. हरे कृष्णा माताजी आप वो लिंक शेयर कर सकते हैं? गुणाश्री माताजी, हरे कृष्णा। हरे कृष्णा। एक मिनट माताजी। हरे कृष्ण माताजी।